हरि ओम श्री गुरुभ्यो नमः। नमोस्तु रामाय च लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोस्तु रुद्रेन्द्रयमानिलेभ्यः। नमोस्तु चन्द्रार्कमरुद्गणेभ्यः। जयत्यतिबलो रामो लक्ष्मणश्च महाबलः। राजा जयति सुग्रीवो राघवेणाभिपालितः। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं। बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। शरणागत दीनार्थ परित्राण परायणे सर्वस्यार्ति हरे देवी नारायणि नमोस्तुते। जयंती मंगला काली भद्रकाली कृपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। रामाय रामचंद्राय रामभद्राय वेधसे रघुनाथाय नाथाय सीताया पतये नमः। श्री गुरुभ्यो नमः। अद्य पुनः भवतां समक्षं लघुसन्देन्दुशेखरस्थकारक प्रकरणमाश्रित्य व्याख्यानम् अहम् उपस्थापयितुम् आरभे। तत्र अस्मिन् व्याख्याने समागतानां सर्वेषां संस्कृतसेविनां विशेषतः पारम्परिकशास्त्रसंरक्षणतत्पराणां विदुषाम् अहं हृदयेन कार्तज्ञं विज्ञापयामि यत् प्रतिदिनं भवन्तः व्याख्यानं शृण्वन्ति तथैव अनुतिष्ठन्ति भवन्तः इति अस्माकं सर्वेषां संस्कृतज्ञानां संस्कृतविदुषां महत् सौभाग्यं यत् अस्मिन्नपि काले कराले संस्कृतज्ञाः संस्कृतशास्त्रसंरक्षणे सर्वथा कृतसंकल्पाः वर्तन्ते इत्यस्माकं काशिके विदुषाम् अत्यन्तं महत् सौभाग्यम्। पुनश्च अस्य संस्कृतभारतसमूहस्य ये केचनपि सदस्याः भवन्ति तेषां सर्वेषां सदस्यानाम् अहं स्वागतं व्याहरन् तेभ्यः तान् प्रति अहं कार्तज्ञं विज्ञापयामि। तेभ्यः आधमर्ण्यम् अहं ददामि इति अस्माकं सर्वेषां महान् आनन्दस्य विषयः। अत्र प्रथमा विभक्त्यर्थनिरूपणप्रसङ्गे सूत्रद्वयमासीत्। एकं सूत्रं प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा यस्य व्याख्यानं मया कृतं। द्वितीयं सूत्रमस्ति संबोधने च। संबोधने च सूत्रमाश्रित्य केचन पक्षाः मया उद्भाविताः। लघुशब्देन्दुशेखरकारः कान् पक्षान् उपस्थापितवान् इति सर्वप्रथमम् अहं क्रमशः भवतां पुरतः वदामि, उपस्थापयामि, कथयामि। तत्र लघुशब्देन्दुशेखरकारः सर्वप्रथमं संबोधनस्य लक्षणम् उपस्थापितवान्। तदनन्तरं संबोधनस्य किं प्रयोजनम् इति व्यवस्थापितं नागेशभट्टेन। एवञ्च संबोधनविभक्त्यन्तार्थस्य कुत्र अन्वयः यदि विधेयभूतायां क्रियायाम् अन्वयश्चेत् तदा तत्र प्रयोजनं किमस्ति। एतत् सर्वम् एतान् पक्षान् मनसि कृत्य
संबोधने च सूत्रम स्वकीयं व्याख्यानमत्र व्यवस्थापितं नागेशभट्टेन। तादृशं नागेशभट्टीयं वाक्यमनुसृत्य भवतां पुरतः अहं ह्यः संबोधनस्य स्वरूप विषये प्राचीन नव्य मतभेदेन मया पक्षविशेषः उपस्थापितः। किंच संबोधनं कुत्र भवति तदा नागेशभट्टः वदति स्म संबोध्यतावच्छेदकरूपेण ज्ञातपदार्थं प्रति संबोधनं भवद्भिः अनुसन्देहः ध्यानन्देयः संबोध्यः कः भवति यं प्रति अस्माभिः संबोधनं क्रियते तादृशः संबोध्यः कः यस्य ज्ञानं भवति संबोध्यमानजनस्य ज्ञानं भवति संबोध्यतावच्छेदकरूपेण पदार्थः ज्ञातो भवति तदैव संबोधनम् अस्माभिः क्रियते। हे देवदत्त अहं व्रजामि हे राम इत्यादि शब्दप्रयोगः अस्माभिः क्रियते। किंतु यत्र संबोध्यतावच्छेदकरूपेण पदार्थः ज्ञातः नास्ति तत्र संबोधनम् आगच्छति चेत् तदा सर्वथा समीचीनं नास्ति। यदि कश्चित् जनः एवं ब्रूयात्, कीदृशं ब्रूयात्, इंद्रशत्रुर्विवर्धस्व इदं वाक्यं श्रीमद्भागवते आगतं। यद्यपि संबोधन विषयकं व्याख्यानमस्ति अतएव अहं तद्वाक्यम् अनुगृहीतम्। श्रीमद्भागवतस्य निरूपण प्रसंगे व्यासेन एकं संबोधन पदघटितं वाक्यं श्लोके प्रयुक्तम्। इंद्रशत्रोर्विवर्धस्व इत्याकारकं वाक्यम्। इंद्रशत्रुः कः आसीत्? वृत्रासुरः। तस्मिन् वृत्रासुरे इंद्र कर्मक समन कर्तृत्वं ज्ञातं नासीत् तस्मिन् काले। यस्मिन् काले प्रयोगः आसीत् इंद्र हे इंद्र शत्रोः इत्याकारक संबोधन पदस्य प्रयोगः यस्मिन् काले तस्मिन् काले संबोध्यमाने जने वृत्रासुरे अवच्छेदकतया संबोध्यतावच्छेदक रूपेण पदार्थस्य इंद्र समन कर्तृत्व रूपेण तस्य संबोध्यमानस्य पदार्थस्य ज्ञानं विना यदि व्यासेनापि हे इंद्र शत्रो विवर्धस्व इत्याकारकं वाक्यं प्रयुक्तं तदपि वाक्यम आर्षम न व्याकरणेन सर्वथा साधु वाक्यम परिनिष्ठितं वाक्यम आर्ष प्रयोगः तत्वाक्यम आर्षम। एतस्मिन् संदर्भे तावद अहम् इदानीं वदामि यत् ह्यः संबोधनस्य किं स्वरूपमासीत् मया निरूपितम् अक्षरशः पंक्तिशः। यथा नागेशभट्टः कथयति संबोधनम् अभिमुखीकरणम् इति लक्षणं। संबोधनं किमस्ति? अभिमुखीकरणम्। अभिमुखीकरणम् इत्यस्य अर्थः अभिमुखीकरणानुकूलव्यापारः। अभिमुखीकरणानुकूलव्यापारवान् कः भवति? हे राम इत्याकारक संबोध्य मानः कश्चित् जनः अभिमुखीकरणानुकूलव्यापारवान्। व्यापारः कुत्र तिष्ठति? प्रयोक्तृवृत्तिव्यापारेण संबोध्यमाने पदार्थे रामपदार्थे अभिमुखीकरणम् इत्याकारकं फलं व्यापारेण उत्पन्नं फलं तावत् पुनः संबोध्यमाने जने उत्पद्यते। तर्हि अभिमुखीकरणम् एव व्यापारेण जन्यं यद् अभिमुखीकरणं प्रयोक्तृवृत्तिव्यापारेण जन्यं यद् अभिमुखीकरणम् अभिमुखीभवनं वा तदेव फलं तावत् संबोध्यमाने पदार्थे भवति। तर्हि अभिमुखीकरणम् इत्याकारकं यत् फलमस्ति व्यापारजन्यं फलं तदेव संबोधनं। तस्य अभिमुखीकरणस्य स्वरूपं मया ह्यः तावद् उक्तमासीत् यत् सिद्धस्याभिमुखी भावं मात्रं संबोधनं विदुः प्राप्ताभिमुख्यो ह्यर्थात्मा क्रियासु विनियुज्यते। एतस्यैव श्लोकस्य भर्तृहरिणा प्रणीतस्य पद्यस्य समग्रं व्याख्यानं शब्देन्दुशेखरे तावन्निहितं वर्तते। एतदतिरिक्तं किमपि नास्ति। एतस्यैव पद्यस्य संबोधनपदं यच्च क्रियायां विशेषणं निघातोत्र तथा सति एतस्य पद्यस्य पद्यद्वयस्य वा सम्पूर्णं विवरणं लघुशब्देन्दुशेखरे नागेशभट्टेन व्यवस्थापितम्। अतएव तावत् नागेशेन उच्यते
अभिमुखीकरणं संबोधनम तस्य अभिमुखीकरण रूपस्य संबोधनस्य प्रयोजनं किमस्ति फलं किमस्ति किमर्थम् अभिमुखी भवति अनभिमुखः कश्चित् जनः अभिमुखः भवति सम्मुखी भवति प्राप्ताभिमुख्यः यतः अयं पूर्णात्मा प्राप्तम् आभिमुख्यं येन असौ प्राप्ताभिमुख्यः अयम् अर्थात्मा तर्हि एतस्य अर्थात्मनः प्राप्ताभिमुख्यस्य अर्थात्मनः संबोध्यमानस्य जनस्य यत् संबोधनं वर्तते अभिमुखीकरणरूपं संबोधनं तस्य संबोधनस्य प्रयोजनं किमस्ति किं फलं तदा नागेशभट्टः कथयति प्रवृत्तिनिवृत्ति इति प्रयोजनम् अतएव लिखति फलं तत्फलं प्रवृत्तिनिवृत्ति तत्पदेन किंग्राह्यं संबोधनम यच्च संबोधनम अभिमुखीकरणात्मकं तादृशस्य अभिमुखीकरणस्य रूपस्य संबोधनस्य किं प्रयोजनं किं फलं तदा नागेशः कथयति प्रवृत्तिनिवृत्ति प्रवृत्तिश्च निवृत्तिश्च इति प्रवृत्तिनिवृत्ति क्वचित् प्रवृत्तिः आसीत् निवृत्तिः भवति यत्र यस्मात् निवृत्तिः तदा क्वचित् प्रवर्तते अतः प्रवृत्तिनिवृत्ति एतदुभयात्मकं प्रवृत्तिनिवृत्ति उभयात्मकम् इदं फलं संबोधनस्य संबोध्यमानः जनः प्रवृत्तश्चेत् निवृत्तः निवृत्तश्चेत् प्रवृत्तः अतः तस्मिन् संबोध्यमाने जने प्रवृत्तिनिवृत्ति आगच्छतः अतः संबोध्यमाने पदार्थे प्रवृत्ति आगच्छति निवृत्तिश्च आगच्छति अभिमुखीकरणेन अतः अभिमुखीकरणात्मकं यत् संबोधनं तस्य संबोधनस्य इदमेव प्रयोजनं यत् संबोध्यमानः कश्चित् जनः प्रवृत्तो भवति निवृत्तो भवति अतः तस्मिन् पदार्थे प्रवृत्तिः तिष्ठति निवृत्तिश्च तिष्ठति अतः प्रवृत्तिनिवृत्तित्युभयं तावत् संबोधनविभक्त्यन्तस्य संबोधनपदार्थस्य अभिमुखीकरणस्य इदं प्रयोजनम् एवंच अग्रे नागेशः कथयति संबोध्यतावच्छेदकरूपेण इदं वाक्यमागतं संबोध्यतावच्छेदकरूपेण ज्ञातस्य सिद्धस्य संबोध्यतावच्छेदकरूपेण सिद्धिं विना तत्त्वासंभवः इति वाक्यं नागेशस्य संबोध्यतावच्छेदकरूपेण संबोध्यस्य सिद्धिं विना तत्त्वासंभवः अस्य वाक्यस्य किं तात्पर्यं संबोध्यतावच्छेदकरूपेण संबोध्यमानः कश्चित् जनः तस्मिन् सः जनः संबोध्यः तस्मिन् जने संबोध्यता संबोध्यतावच्छेदकरूपेण तत्र पदार्थः सिद्धश्चेत् तदैव संबोधनं यदि संबोध्यतावच्छेदकरूपेण सिद्धिर्नास्ति सिद्धस्याभिमुखी भावः यदि सिद्धः नास्ति सिद्धिर्न विद्यते पूर्वतः संबोध्यतावच्छेदकरूपेण पदार्थस्य सिद्धिर्नास्ति पूर्वतः एव पदार्थः नास्ति ज्ञातरूपेण अतः संबोध्यतावच्छेदकरूपेण सिद्धिं विना ज्ञातं विना ज्ञानं विना तत्त्वासंभवः संबोधनत्वासंभवः तत्त्वासंभवः इत्यस्य अर्थः संबोधनत्वासंभवः अतः संबोध्यतावच्छेदकरूपेण सिद्धिं विना तत्त्वासंभवः मने संबोधनत्वासंभवः तस्मिन् संबोध्यमाने जने संबोधनपदस्य संबोधनविभक्त्यन्तस्य प्रयोगः कर्तुं शक्यः तर्हि संबोधनविभक्त्यन्तप्रयोगः तत्रैव संबोध्यमाने जने कर्तुं शक्यते यत्र संबोध्यस्य पदार्थस्य पूर्वतः ज्ञानम् अस्ति वयं जानीमः अयं संबोध्यमानः जनः सर्वथा सिद्धः एतस्मिन् विषये सर्वथा अस्माभिः अनुभूयते तथैव तं प्रति संबोधनविभक्त्यन्तप्रयोगः अस्माभिः क्रियते हे राम मां पाहि यदि रामं नैव जानामि रामं वयं नैव जानीमः तर्हि मत्कर्मकं त्वत्कर्तृकं प्रेरणा विषयीभूतं रक्षणं रामोद्देश्यकम् इति रामम् उद्दिश्य रक्षण रूपस्य विधेयस्य कथनत्वासंभवः यदि रामं नैव जानीमः रामः अयं रामः रक्षणं कर्तुं शक्नोति अयं रामः रक्षणं कर्तुं समर्थः अतः रक्षणक्रियां प्रति एतस्य सामर्थ्यं संबोध्यतावच्छेदकरूपेण संबोध्यः रामः संबोध्यतावच्छेदकं रामत्वं रामत्वेन संबोध्यः रामः संबोध्यता रामे संबोध्यतावच्छेदकं रामत्वं
तर्हि रामत्वेन रामं वयं जानीमश्चेत् तदा उच्यते हे राम संबोधन विभक्त्यन्तस्य प्रयोगः। यदि रामत्वेन रामं नैव जानीमः तदा हे राम इति पाहि वक्तुम् अशक्यम्। अतः नागेशः स्थिरीकृतः नागेशेन यत् संबोध्यतावच्छेदकरूपेण सिद्धिं विना तत्त्वासंभवः संबोधन विभक्त्यन्त प्रयोगः संभवः संबोधनत्वा संभवः। अतः आदौ संबोध्यस्य पदार्थस्य ज्ञानम् अपेक्षितं भवति, तदनन्तरमेव तस्मिन् पदार्थे संबोधन विभक्त्यन्त क्रियते। हे राम इत्याकारक प्रयोग क्रियते विभक्ति संबोधने आगच्छति। तदा यदि संबोध्यतावच्छेदक रूपेण रामत्वेन न तं जानामि तदा हे राम इत्याकारक प्रयोगः संबोधन विभक्त्यन्त प्रयोगः असंभवः इति नागेशेन उक्तम्। तर्हि यदि संबोध्यतावच्छेदक रूपेण ज्ञातं प्रत्येव संबोधनं तदा भवद्भिः अनुभूयते यदि यस्य पदार्थस्य आदौ ज्ञानं भवति तदा ज्ञात पदार्थः सर्वत्र उद्देश्यतया तावद् आगच्छति। ज्ञात पदार्थे उद्देश्यः यः पदार्थः ज्ञातः भवति स एव उद्देश्यः। यथा इकोणज सूत्रे इकं जानीमः तत्संबंधिनं ततस्थानिकं यणं नैव जानीमः। अतः पूर्वतः एक पदार्थस्य ज्ञाने ज्ञानं वर्तते, ज्ञाने सत्येव इदम् उद्देश्यम्। तत्संबंधिनः यणः ज्ञानाभावात् अपूर्वत्वेन सा विधेया। तथैव अत्रापि हे राम इत्याकारक प्रयोगः तदैव कर्तुं शक्यः यदा रामत्वेन रामं वयं जानीमः। यदि पूर्वतः एव राम पदार्थ ज्ञातः तदा अत्र रामः रामित्याकारकः पदार्थः उद्देश्यभूतः। तस्मात् उद्देश्यभूते पदार्थे एव संबोधन विभक्तिः आगच्छति इति सिद्धान्तः। यः उद्देश्यभूतः अतएव कथयति संबोध्यतावच्छेदक रूपेण इत्यस्य अर्थः उद्देश्यतावच्छेदक रूपेण। विधेयः कः रक्षणम्। हे राम मां पाहि इत्यत्र विधेयः कः रक्षणम्। अतएव रक्षणे विधेये उद्देश्यतावच्छेदक रूपेण ज्ञातः यः उद्देश्यः तस्य उद्देश्यस्य संबोधन विभक्त्यन्त पदार्थस्य विधेयभूतायां क्रियायाम् उद्देश्य विधेय भावेन अन्वयः। अतएव आगच्छति संबोधन पदं यच्च क्रियायां विशेषणं संबोधन विभक्त्यन्तार्थस्य अन्वयः सर्वत्र विधेयभूतायां क्रियायां भवति। अतएव नागेशः अग्रे उच्यते अनुवाद्ये ऐसा विभक्ति ऐसा संबोधन विभक्ति अनुवाद्ये उद्देश्ये आगच्छति। यतो हि उद्देश्यः एव आदौ ज्ञाता भवति। ज्ञातं विना विधेयत्वा उद्देश्यस्य ज्ञानं विना विधेयत्वा संभवः। अतः संबोध्यतावच्छेदक रूपेण ज्ञा सिद्धिं विना एतस्य तत्त्वासंभवात्। अतएव अग्रे लिखति अनुवाद्ये ऐसा विभक्ति। अनुवाद्ये उद्देश्ये इत्यर्थः। उद्देश्ये एव उद्देश्य पदार्थे एव ऐसा विभक्ति भवति। अतः रामः राम इत्याकारकं तावद् यः अर्थः रामस्य सः अर्थः उद्देश्यभूतः तदर्थबोधकं यत् प्रातिपदिकं रामिति तस्मात् प्रातिपदिकात् उद्देश्यभूतात् प्रातिपदिकात् संबोधन विभक्ति आगच्छति यस्य अर्थः अभिमुखीकरणम्। अभिमुखीकरण रूपः यः अर्थः भवति सः प्रत्ययार्थः। कस्य प्रत्ययस्य प्रथमा विभक्त्यर्थः। प्रथमा विभक्त्यर्थः यत् अभिमुखीकरणं तच्च अभिमुखीकरणं कुत्र विशेषणं प्रकृत्यर्थे रामे। संबोधन पदार्थे वर्तमानं यत् प्रातिपदिकं तस्मात् प्रथमा स्वार्थे प्रातिपदिकार्थे। तर्हि राम शब्दात् या विभक्तिः आगता जस्य विभक्तेरर्थः तावदर्थः कः वर्तते विभक्तेरर्थः अभिमुखीकरणम्। तो राम शब्दात् संबोधन पदात् प्रातिपदिकात् आगता या विभक्तिः सुविभक्तिः तस्याः विभक्तेरर्थः अभिमुखीकरणम्। अभिमुखीकरणानुकूल व्यापारः। तर्हि अभिमुखीकरणं यः अर्थः वर्तते स तद अभिमुखीकरणं प्रत्यार्थः। स च प्रत्यार्थः कुत्र तिष्ठति
केन संबंधेन कुत्र अन्वितो भवति अतः प्रकृत्यर्थे राम पदार्थे अभिमुखीकरणस्य अन्वयः भवति तस्मात् अभिमुखीकरणत्व विशिष्टः रामः अभिमुखी भवन विशिष्टः रामः व्यापारः कुत्र तिष्ठति प्रयोक्तरि हे राम इत्याकारक शब्द प्रयोग करता यहाँ वर्तते तस्मिन् प्रयोक्तरि व्यापारः तेन व्यापारेण रामे अभिमुखीकरणम् उत्पद्यते अभिमुखीकरणं यद् उत्पद्यते तस्य अभिमुखीकरणस्य प्रथमा विभक्त्यर्थस्य अन्वयः कुत्र प्रकृत्यर्थे रामे तस्मात् अभिमुखी भवत् रामः तस्मात् अभिमुखी भवत् रामोद्देश्यकम् मत माम पाहि मत कर्मकम त्वत्कर्तृकम पाहि इत्यस्य कर्ता त्वं तर्हि अभिमुखी भवत् रामोद्देश्यकम मत कर्मकम त्वत्कर्तृकम प्रेरणा विषयीभूतम पाहि इत्यस्य अर्थः रक्षणं लोट लकारः विधौ आगतः विधिः प्रेरणं तर्हि प्रेरणा विषयीभूतम् इदं रक्षणं वर्तते रक्षणस्य कर्ता त्वं वर्तते अतः त्वत्कर्तृकम् मामिति कर्म वर्तते अतः मत कर्मकं रक्षणं तस्य रक्षणस्य उद्देश्यं किमस्ति हे रामिति अतः रामोद्देश्यकं तस्मिन् उद्देश्ये भूते पदार्थे प्रथमा विभक्ति कस्मिन् अर्थे संबोधने संबोधनस्य अर्थः अभिमुखी भवनं कुत्र अन्वितो भवति प्रकृत्यर्थे अतः अभिमुखी भवत् रामोद्देश्यकं मत कर्मकं त्वत्कर्तृकं प्रेरणा विषयीभूतं रक्षणम् इति शाब्दबोधः भवति संबोधन विभक्त्यन्त पद घटितस्य वाक्यस्य अतएव ग्रंथः द्रष्टव्यः अतएव ग्रंथकारा लिखा अतएव इत्यस्य अन्वयः अनुवाद्ये एषा विभक्तिः उद्देश्य पदार्थे एषा विभक्तिः इति अंगीकारादेव एतस्य संबोधन विभक्त्यन्तार्थस्य क्रियायाम एव अन्वयः उद्देश्य विधेय भावेन इति शेखरकारः लिखति इदानीम् अवलोकनीयम् अतएव इत्यस्य अर्थः अनुवाद्ये एषा विभक्तिः इति अंगीकारादेव विधेयभूत क्रियायाम विधेयभूता या क्रिया रक्षणात्मिका क्रिया वर्तते रक्षणं यद् विधेयभूतं वर्तते तस्यां क्रियायाम् एतस्य अन्वयः एतस्य इत्यस्य संबोधन विभक्त्यर्थस्य अन्वयः केन संबंधेन तो अग्रे नागेशभट्टः कथयति उद्देश्यतया इत्यस्य अर्थः उद्देश्य विधेय भाव संसर्गेण राहे राम उद्देश्यं पाहिति विधेयभूता क्रिया तर्हि संबोधन विभक्त्यन्तार्थस्य उद्देश्यभूतायां क्रियायाम् उद्देश्यतया अन्वयः यतः इयं विभक्तिः उद्देश्ये आगच्छति अतः अवश्यं कश्चन विधेयः स्यादेव यदि कश्चन विधेयः न स्यात् तदा इदम् उद्देश्यं कस्य इति सर्वथा संगतं स्यात् सर्वथा साकांक्षं स्यात् अत्र विधेयः रक्षण विधेयभूता रक्षणक्रिया वर्तते तस्यां क्रियायाम् उद्देश्यभूतस्य संबोधन विभक्त्यन्तार्थस्य उद्देश्यतया अन्वयः इत्यस्य अर्थः उद्देश्य विधेयभावेन अन्वयः तस्मात् नागेशभट्टेन एतत् प्रतिपादितं यत् संबोधनस्य किं लक्षणम् अभिमुखीकरणं स अभिमुखीकरणस्य को अन्वयः प्रकृत्यर्थे तर्हि तादृशस्य प्रत्यार्थ विशिष्टस्य प्रकृत्यर्थस्य संबोधन विभक्त्यन्तार्थस्य कुत्र अन्वयः विधेयभूत क्रियायां केन संबंधेन उद्देश्य विधेयभावेन यतः कथम अन्वयः यतः उद्देश्ये इयं विभक्ति आगच्छति एतत् सर्वं सम्यक्तया निरूपितम् इदानीं प्रयोजनं निरूपयति कस्य प्रयोजनं भवद्भिरुक्तम् उद्देश्यतावत् संबोध्यतावच्छेदक रूपेण ज्ञात पदार्थं प्रति संबोधनं भवति इति भवद्भिरुक्तम् अतएव अनुवाद्ये उद्देश्ये इयं विभक्तिः अनुवाद्ये इत्यस्य अर्थः उद्देश्यते उद्देश्ये तर्हि उद्देश्यतावच्छेदक रूपेण संबोध्यतावच्छेदक रूपेण पदार्थः सिद्धश्चेत् तदा इयं विभक्ति तस्मिन् उद्देश्ये अनुवाद्ये आगच्छति अतएव विधेयभूतायां क्रियायाम् एतस्य विभक्त्यन्तार्थस्य अन्वयः इति सर्वम् आगतम् इदानीं फलं निरूपयतु कश्चन अतएव इत्यस्य अर्थः अनुवाद्ये एषा विभक्तिः किंच उद्देश्यतावच्छेदक रूपेण ज्ञातं प्रत्येव संबोधनमिति अंगीकारादेव
संबोध्यतावच्छेदक रूपेण ज्ञातम प्रत्येव संबोधनमिति अंगीकारादेव। यदि संबोध्यतावच्छेदक रूपेण ज्ञातम भवति तदैव संबोधन विभक्त्यंत तस्य प्रयोगः संबोधनार्थे विभक्ति आगच्छति अन्नान्यथा। अतएव इति सर्वम अंगीकारादेव। राजा भव युद्धस्य इति वाक्यम इत्यस्मिन्नर्थे हे राजन युद्धस्य न प्रयोगः। इदानीं ध्यानं देयं सर्वैः। राजा भव युद्धस्य, प्रथमं राजा भव तदनन्तरं युद्धस्व। युद्धस्व क्रिया वर्तते। युद्धस्व इत्याकारक क्रियां प्रति राजा भव इत्यत्र राजपदार्थः उद्देश्य नास्ति। कथम इदानीं राजा राजात्वेन राजपदार्थस्य ज्ञानमेव नास्ति। यतो हि इदानीं राजा भव राजा नास्ति, युवराजः वर्तते। कश्चन युवराजः वर्तते न राजा, तथापि उच्यते राजा भव युद्धस्य। तर्हि राजा भव युद्धस्य एतस्मिन्नर्थे हे राजन युद्धस्य इति संबोधन विभक्त्यन्त प्रयोगः कर्तुम् अशक्यः। कथं तस्मिन् युवराजे राजा राजपदार्थ संबोध्यतावच्छेदक राजात्वेन राजपदार्थस्य ज्ञानं नास्ति। अतः संबोध्यतावच्छेदक रूपेण राजात्वस्य युवराज पदार्थे ज्ञानाभावात् युवराजे हे राजन युद्धस्य इत्याकारक प्रयोगः कर्तुम् अशक्यः। अतः हे राजन युद्धस्य अयं प्रयोगः कुत्र भविष्यति? यत्र राजा पूर्वतः एव अस्ति। इदानीं सः राजा भवेत् इति न, राजा अस्ति, पूर्वतः एव राजा वर्तते। राजात्वेन राजपदार्थः ज्ञातः। अतः राजानं प्रति हे राजन युद्धस्य, युवराजं प्रति राजा भव युद्धस्य इति वाक्यद्वयस्य प्रयोगः। यदि युवराजं प्रति प्रयोगः क्रियते तदा हे राजन युद्धस्य नहीं, राजा भव युद्धस्य। यदि राजानं प्रति प्रयोगः क्रियते तदा हे राजन युद्धस्य। कथम राजानं प्रति प्रयोगः क्रियते तदा संबोधन विभक्तिर्भविष्यति। क्यों? राजानं प्रति राजात्वेन राजपदार्थस्य ज्ञानं वर्तते, किन्तु युवराजं प्रति हे राजन इति प्रयोगः भवितुं नार्हति। कथं? युवराजे राजात्वेन राजपदार्थः अज्ञातः। यदि अज्ञातश्चेत् तदा अज्ञाते पदार्थे तावत् संबोधन विभक्तिः नागच्छति। अतः कुत्र राजा भव युद्धस्य प्रयोगः, कुत्र हे राजन युद्धस्य प्रयोगः इति व्यवस्थैव प्रयोगः, व्यवस्थया प्रयोगः कर्तव्यः। अर्थात यदि राजा सिद्धः राजात्वेन राजपदार्थः ज्ञातः तदा राजानं प्रति हे राजन युद्धस्य। यदि राजात्वेन इदानीं राजा न अस्ति न ज्ञातः, राजा अस्त्येव नहीं, युवराजा वर्तते, ततः युवराजं प्रति हे राजन युद्धस्य इति प्रयोगो न भवति। राजा भव युद्धस्य इत्याकारक प्रयोगः युवराजं प्रति, राजानं प्रति हे राजन युद्धस्य इत्याकारक प्रयोगः इति वाक्यद्वय प्रयोगः व्यवस्थैव कर्तव्यः। न राजा युवराजं प्रति राजा भव युद्धस्य इत्यस्मिन्नर्थे हे राजन युद्धस्य इत्याकारक प्रयोगः न कर्तव्यः इति व्यवस्थैव प्रयोगः। अतएव संबोध्यतावच्छेदक रूपेण ज्ञातं प्रत्येव संबोधनं भवति इति अंगीकारादेव। अतः युवराजस्य संबोध्यतावच्छेदक रूपेण राजात्वेन ज्ञानासंभवात् ज्ञानाभावात् तत्र हे राजन युद्धस्य प्रयोगः न भवति। हे राजा भव युद्धस्य अयमेव प्रयोगः युवराजं प्रति भवति। अतएव शेखरकारः लिखति इदानीं द्रष्टव्यः अतएव इत्यस्य अर्थः संबोध्यतावच्छेदक रूपेण ज्ञातं प्रत्येव संबोधनमिति अंगीकारादेव। राजा भव युद्धस्य हे राजन युद्धस्य अनयोः वाक्ययोः व्यवस्थयैव प्रयोगः, व्यवस्थया प्रयोगः कर्तव्यः। कुत्र अयम् अस्य वाक्यस्य प्रयोगः, कुत्र अस्य वाक्यस्य प्रयोगः। अतः राजानं प्रति हे राजन युद्धस्य अस्य वाक्यस्य प्रयोगः, युवराजं प्रति हे राजन युद्धस्य इति प्रयोगः न कर्तव्यः। राजा भव युद्धस्य इत्याकारक वाक्यस्य प्रयोगः। अतः व्यवस्थयैव प्रयोगः कर्तव्यः इति ग्रन्थकारेण व्यवस्थापितं। भवद्भिः ज्ञातं यदि कश्चन संबोध्यतावच्छेदक रूपेण पदार्थ ज्ञातः तदा तं प्रत्येव संबोधनम्, अज्ञातश्चेत् न संबोधनम्। अतएव श्रीमद्भागवते इंद्रशत्रो हे इंद्रशत्रो विवर्धस्व इत्याकारक प्रयोगः आर्ष प्रयोगः। यतो हि वृत्रासुरस्य इंद्र समन कर्तृत्वेन ज्ञातं नासीत्। इदानीं सः इंद्र समन कर्ता इति अज्ञातः। यतो हि युद्ध प्रचलन काले जयात् पूर्वमेव इदानीं पुरोहितेन एतदुक्तं हे इंद्रशत्रो
तत्र इंद्र शत्रुत्वमेव नासीत् अतः इंद्र शत्रुत्वस्य ज्ञानाभावे हे इंद्र शत्रु इत्याकारक संबोधन विभक्त्यंत प्रयोग सर्वथा आर्ष प्रयोग तत्र इंद्र शत्रु विवर्धस्व इत्याकारकम वाक्यम सर्वथा आर्ष वाक्यम व्याकरण दिशा इत्याकारकम वाक्यम परिनिष्ठितं नास्ति यतो हि इंद्र शत्रोः वृत्रासुरस्य संबोध्यतावच्छेदक रूपेण इंद्र शत्रुत्वेन तस्य ज्ञानं नास्ति अतः संबोधन विभक्ति नागमिष्यति तस्मात् कथम इंद्र शत्रु इत्याकारक संबोधन विभक्त्यंत पद प्रयोगः तदा आर्ष प्रयोगः इति वक्तव्यम् मन्येऽहं भवद्भिः सर्वैः अवगतम्। पुनः यदि संबोधन विभक्ति ही आगता कुत्र हे राम माम पाहि एतस्य संबोधने च सूत्रस्य उदाहरणम् सिद्धांत कौमुद्यामपि इदम् उदाहरणम् परिभाषेन प्रौढ़ मनोरमायाः इदम् उदाहरणम् लघु शब्देन्दुशेखरेपि उदाहरणम् आगतम् हे राम माम पाहि हे राम माम पाहि हे राम इत्यत्र रक्षण क्रियायाः उद्देश्यः वर्तते राम इत्याकारक पदार्थ तस्य पदार्थस्य रामत्वेन ज्ञातः ज्ञानं वर्तते अतः तं प्रति संबोधन विभक्तिः आगच्छति ज्ञातत्वात् अतः हे राम इति संबोधन विभक्त्यन्त प्रयोगः तत्र कथम् अन्वयः हे राम इत्यस्य कुत्र अन्वयः राम पदार्थस्य तत्रापि हे राम इति राम पदोत्तर जायमाना या संबोधनार्थे विभक्तिः आगता तस्य विभक्त्यर्थस्य कुत्र अन्वयः तरी इदानीं निरूपयति हे राम राम पदोत्तर्या संबोधने विभक्ति आगता यस्य अर्थः अभिमुखी भवनं तस्य विभक्त्यर्थस्य अभिमुखी भवन रूपस्य विभक्त्यर्थस्य प्रकृत्यर्थे राम पदार्थे अन्वयः तस्मात् अभिमुखी भवत् रामः तरी अभिमुखी भवन विशिष्टः अयं रामः तरी अभिमुखी भवन भवत् रामः इति उद्देश्यं वर्तते कस्य रक्षणक्रियायाः अतः रक्षणक्रियायाम् उद्देश्य विधेय भावेन अन्वयः तस्मात् अभिमुखी भवत् रामोद्देश्यकम् मामित्यस्य अर्थः मम कर्मकम् त्वत्कर्तृकम् प्रेरणा विषयीभूतं रक्षणम् इति तावत् वाक्यस्य शाब्दबोधः संबोधन विभक्त्यन्त पद घटित वाक्यस्य रामोद्देश्यकम् अभिमुखी भवत् रामोद्देश्यकम् मत्कर्मकं त्वत्कर्तृकं प्रेरणा विषयीभूतं रक्षणम् इति वाक्यस्य शाब्दबोधः अतएव ग्रंथकारः लिखति राम मां पाहि इत्यादौ च अभिमुखी भवद रामोद्देश्यकं स्वयमेव नागेश भट्टेन लिखितम् अभिमुखी भवत् रामोद्देश्यकं किमर्थं भवन्तः विचारयन्तु नागेश भट्टात् पूर्वं किम हे राम माम पाहि इत्यस्य वाक्यस्य शाब्दबोधो केनापि विदुषा न कृतश्चेत् तथा कथम नागेश भट्टेन अनुवादः क्रियते यत्र किं प्रयोजनमासीत् तदा श्रोतव्यं ध्येयञ्च नागेश भट्टात् पूर्वम् एतस्य वाक्यस्य शाब्दबोधः भिन्नः आसीत् नागेश भट्टेन भिन्नः शाब्दबोधः अङ्गीकृतः अतएव शाब्दबोधं लिखति नागेश भट्टः अन्यथा लेखनस्य कोपयोगः तर्हि नागेश भट्टात् पूर्वं दीक्षित प्रभृतयः कैयटादयः ये आचार्याः बभूव तेषां मते अस्य वाक्यस्य शाब्दबोधः कीदृशः यस्य शाब्दबोधस्य स्वीकारः नागेशेन न कृतः भिन्नेव शाब्दबोधः नागेश भट्टैः अंगीकृतः जहाँ अंगीकृतः तं लिखति तर्हि एतस्मात् पूर्वं कीदृशः शाब्दबोधः तदा ध्यानं देयम् प्राचीनानां मते संबोधन विभक्त्यर्थस्य हे राम इत्यत्र राम पदोत्तर्या संबोधनार्थे आगता विभक्ति तस्य विभक्त्यर्थस्य प्रकृत्यर्थे विशेषणं नास्ति अपितु प्रकृत्यर्थस्य संबोधन विभक्त्यर्थे विशेषणम् इति भेदः सः कथयति राम विशिष्टं यद अभिमुखी भवनं तदुद्देश्यकं रक्षणं नहि अभिमुखी भवन विशिष्टं रामः तरी अतएव भेदः प्राचीन नव्यानां मते प्राचीना कथयन्ति यः रामपदोत्तर विभक्तिः संबोधने आगता तस्याः संबोधन विभक्तेः यः अर्थः अभिमुखीकरणम् अभिमुखी भवनं तस्मिन् अभिमुखी भवन रूपे विभक्त्यर्थे प्रकृत्यर्थस्य राम पदार्थस्य अन्वयः अभिमुखी राम वृत्ति यत् अमुखी भवनम तदुद्देश्यकं रक्षणम एतद् दिशा शाब्दबोधः किंतु नागेशः कथयति एतादृशी स्थितिः नास्ति कथं
राम शब्दात्पदात् या विभक्ति आगता तस्या विभक्ते यः अभिमुखी भवनमर्थः तस्य विभक्त्यर्थस्य संबोधन विभक्त्यर्थस्य अन्वयः प्रकृत्यर्थे भवति। अभिमुखी भवत् राम आधेयत्वेन अभिमुखी भवत् रामः अभिमुखी भवत् रामोद्देश्यकम नई राम विशिष्टम यद अभिमुखी भवनम तदुद्देश्यकम रक्षणम इत्याकारक वाक्यार्थबोधा नागेशेन नांगीक्रियते। अतएव प्राचीन मतम खंडयितुम इति स्वकीयं मतम उपास्थापयितुं च वैलक्षण्यं च उपस्थापयितुं शाब्दबोधम उपस्थापयति नागेश भट्टः। अन्यथा यदि शाब्दबोधे ऐक्यम स्यात् तदा शाब्दबोध उपस्थापनस्य आवश्यकता नासीत्। एतस्मात् पूर्वं बहु अस्य वाक्यस्य शाब्दबोधः कृतः आसीत् किन्तु अस्य वाक्यस्य शाब्दबोधः प्राचीनैः भिन्नः अङ्गीकृतः। अतएव तन्मतम् इदानीं खण्डयितुं नागेशः इदानीं स्वकीयं ग्रन्थम् उपस्थापयति, ग्रन्थस्य नावीन्यम् उपस्थापयति, ग्रन्थस्य वैलक्षण्यम् उपस्थापयति। अतएव शाब्दबोधं हे राम मां पाहि इत्यत्र उपस्थापयति। अभिमुखी भवत् रामोद्देश्यकम नहि राम विशिष्टम अभिमुखी भवनमिति बोधा एतत् खण्डयितुम् इदानीं लिखितम् अन्यथा लेखनस्य उपयोगः नासीत् इति ध्यानं देयम्। अतः अभिमुखी भवत् रामोद्देश्यकम प्रवर्तना विषयः इत्यस्य अर्थः यतो हि लोट लकार आगतः तो तत्कर्तृकं प्रेरणा विषयीभूतं मत्कर्मकं रक्षणम् इति बोधः इत्याकारक बोधा नागेश मते भवति। पुनः प्राचीन मतम खंडयितुं प्राचीन मतं च योजयितुं अन्यत् उदाहरणमपि विचारयति नागेशः। प्राचीनैः वाक्यपदीयकारैः ब्रजानि देवदत्त निघातोत्र तथा सती इति भर्तृहरिणा संबोधन विभक्त्यन्तस्य क्रियायाम् अन्वयः ब्रजानि देवदत्त इति निघातोत्र तथा सती इति संबोधन पदम यच्च क्रियायां विशेषणं ब्रजानि देवदत्त इति निघातोत्र तथा सती इति भर्तृहरिणा वाक्यपदीये एकम् उदाहरणं दत्तं ब्रजानि देवदत्त इत्याहे देवदत्त अहं ब्रजानि देवदत्त निघातोत्र तथा सती यतः देवदत्तस्य ब्रजन क्रियायाम् अन्वयः अतएव संबोधन विभक्त्यन्ते निघातस्य सिद्धि अन्यथा निघातः न स्यात्। अतः इदानीम् उच्यते ब्रजानि देवदत्त हे देवदत्ते अहं ब्रजानि यद् भर्तृहरिणा या तदनुयायिभिः आचार्यैः दीक्षित प्रभृतिभिः कैयटादिभिः हे देवदत्ते अहं ब्रजानि इत्याकारकं यद् उदाहरणम् अंगीकृतं प्राचीनैः तत् समीचीनं न वा इत्यपि विचारम् इदानीं करोति नागेशः। अहं हे देवदत्त अहं ब्रजानि अत्र देवदत्ते देवदत्त पदार्थे संबोधन विभक्ति उचिता न वा तदा नागेशः कथयति नोचिता। हे देवदत्ते अहं ब्रजानि इत्यत्र देवदत्ते संबोधन विभक्तेर प्रयोग समीचीनो नास्ति। प्रवृत्ति निवृत्ति रूपस्य संबोधनस्य अभिमुखीकरणस्य फलाभावात् यदि अहं कथयामि हे देवदत्ते अहं ब्रजानि तदा देवदत्ते न प्रवृत्ति न वा निवृत्ति आगच्छति। अतः फलमेव न आगच्छति अभिमुखीकरणस्य। अभिमुखीकरणस्य फलं किमस्ति प्रवृत्ति निवृत्तिश्च। तर्हि अभिमुखीकरण यदि अयं देवदत्तः अभिमुखी भवन विशिष्टः तदा एतस्य देवदत्तस्य ब्रजानीति कथनेन ब्रजानीति क्रियायाम् अन्वये निवृत्ति प्रवृत्ति न भवति। कथं ब्रजानि इत्यत्र प्राप्त काले लोट नहीं विधौ प्रेरणायां लोट। यदि प्रेरणायां लोट लकारः ब्रजानि इत्यत्र स्यात् तदा प्रवृत्ति निवृत्ति अवश्यम् आगच्छेत्। यथा तत्र
पाहीत्याकारक लोट लकारस्य प्रयोगः हे राम मां पाहीत्यादौ पाहीत्यत्र लोट लकारः प्रेरणायाम् आगतः अतएव प्रवर्तना विषयः रक्षणं नागेशेनोक्तम् अत्र प्रवर्तना विषयं गमनम् इति नागेशै नोच्यते तस्मात् ब्रजानित्यत्र लोट लकारः प्रवर्तनायां नैव आगतः अतः विधेः प्रेरणायाश्च भावात् अत्र संबोधन अभिमुखी भवन विशिष्ट देवदत्त पदार्थे न प्रवृत्तिः न वा निवृत्तिः अतः प्रवृत्ति निवृत्ति रूपस्य फलस्य भावात् कथं प्राचीनैः संबोधन विभक्त्यन्त प्रयोगः कृतः हे देवदत्त इत्याकारकः असाधुइति इति नागेशस्य मनसि एवं भूतः प्राचीन आचार्यं प्रति अयं भावः आसीत् मनसि। इदानीं खण्डनीयम् इदम् उदाहरणं योजनीयं वा इति नागेशः विचारयति। हे देवदत्ते अहं प्रजानि प्राप्त काले लोट केषाञ्चित् विदुषाम् इयम् आशंका भविष्यत्येव कथं प्राप्त काले लोट विधि निमन्त्रणामन्त्रणाधीश संप्रश्न प्रार्थनेषु लोट लकारः आगच्छति विधौ आशिश्च अत्र कथं प्राप्त काले लोट केन सूत्रेण तदा प्रैसाति सर्ग प्राप्त कालेषु लोट इति द्वितीयं सूत्रम् श्रीमद्भिः श्रोतव्यं। प्रैसाति सर्ग प्राप्त कालेषु देवदत्त मद गमन कालः प्राप्तः देवदत्तोद्देशकं गमन कालस्य प्राप्तिः वर्तते देवदत्तोद्देशकं गमन प्राप्त विशिष्टं गमनं प्राप्त काल गमन कालः प्राप्ता इत्यर्थः। तर्हि देवदत्तम् उद्दिश्य गमन कालः प्राप्तः इति विधीयते। तर्हि गमन कालः प्राप्तः इति कथनेन देवदत्ते न प्रवृत्तिः न वा निवृत्तिः अतः फलस्य भावात् संबोधनत्वासंभवः इति मनसि कृत्य नागेशः कथयति। अत्र इदम् उदाहरणं तदैव साधु भविष्यति यदा जानीहि इति योज्यते जानीहि इति पदस्य प्रयोगः अध्याह्रियते। हे देवदत्त अहं ब्रजानि त्वं जानीहि यदि जानीहि इति पदप्रयोगः अध्याह्रियते तदा प्रवृत्तिः निवृत्तिः आगमिष्यति। यतो हि देवदत्तस्य अन्वयः ब्रजानि इत्यत्र नास्ति देवदत्तस्य अन्वयः जानीहि क्रियायां देव अभिमुखी भवते देवदत्तोद्देश्यकं मत्कर्तृकं ब्रजन कर्मकं त्वत्कर्तृकं प्रेरणा विषयीभूतं ज्ञानम्। हे देवदत्त अहं ब्रजानि त्वं जानीहि मद गमन कर्मकं त्वत्कर्तृकं प्रेरणा विषयीभूतं ज्ञानम्। तर्हि ज्ञानं करणीयं देवदत्तः त्वं जानातु तदा प्रवृत्ति ज्ञाने प्रवृत्तिश्चागता निवृत्तिश्चागता यतो हि प्रेरणा विषयीभूतः अयं लोट लकारः। अतः जानीहि पदमध्याहृत्य यदि एतादृश प्रयोगः क्रियते हे देवदत्त अहं ब्रजानि त्वं जानीहि जानीत्याकारकं पदमध्याहृत्य यदि संबोधन विभक्त्यन्त घटित वाक्यस्य प्रयोगः क्रियते तदा इदं वाक्यं साधु भविष्यति अन्यथा नैव। अतः ब्रजानित्यत्र प्राप्त काले लोट अतः विधि प्रेरणायां लोट लकारः यत्र भवति तद् घटितं पदम् अध्याहरणीयम्। अतः एतस्य वाक्यस्य बोधः देवदत्तोद्देश्यकं मत्कर्तृकं ब्रजन कर्मकं त्वत्कर्तृकं प्रेरणा विषयीभूतं देवदत्तोद्देश्यकं ज्ञानम् इति दिशा यदि बोधः क्रियते तदा देवदत्ते संबोधन विभक्त्यन्त्यर्थे विभक्तिजन्य पदार्थे तत्र प्रवृत्तिः निवृत्तिश्चागता संबोधन विभक्त्यन्त प्रयोगः साधु। अतएव नागेश भट्टः लिखति भर्तृहरि प्रभृतीनाम् आचार्याणाम् अयमाशयः आसीत् ब्रजानि देवदत्ति इत्यादावपि जानीहि इत्यादि शेषो बोध्यः। अर्थात एतस्य अभिप्रायः जानीहि इति शेषः वर्तते अवशेषः वर्तते जानीहि इत्यस्य अध्याहारः कर्तव्यः। एवञ्च अग्रे आगच्छति तत्र ब्रजनस्य कर्मत्वात् ब्रजनस्य जानीहि क्रियायां केन संबंधेन कर्म ज्ञानं प्रति ब्रजनं कर्म ब्रजन कर्मकं ज्ञानं त्वत्कर्तृकं प्रेरणा विषय। अतः नागेश भट्टः लिखति ब्रजनस्य कर्मत्वात् देवदत्तस्य उद्देश्यत्वात् उभयोः क्रिययोः देवदत्तस्य। तर्हि इदानीं मध्ये किमपि व्यवधानम् आगतमासीत्
अतः अग्रे अहम पुनः उपस्थापयामि। एक तिंग वाक्यम इत्याकारकम यद्वार्तिकम तद्वार्तिकम कथम संगक्षते। यतो ही हे देवदत्त अहम व्रजानि त्वंजानीहि तत्र एकम तिङन्तं नास्ति तिङन्तद्वयम्। यदि तिङन्तद्वयम् यदि तिङन्तद्वयम् तर्हि एक तिङ वाक्यम इति वार्तिकस्य संगति ही कथम भविष्यति। तदा नागेश भट्टः लिखति एक तिंग वाक्यम इत्यस्य अर्थः श्रूयमाण एक तिंग इत्यर्थः। अत्र बहुव्रीहि समासः। एकम तिंग मुख्य विशेषतया एकम तिङन्तं यस्मिन् वाक्ये तद वाक्यम एक तिंग वाक्यम इत्यर्थः। बहुव्रीहि समास द्वारा एक तिंग वाक्यम एक मुख्य विशेष्यतया एकम तिङन्तं यस्मिन् वाक्ये तद वाक्यम एक तिंग वाक्यम। तर्हि हे देवदत्त अहम व्रजानि त्वंजानीहि इत्यस्मिन् वाक्ये यद्यपि तिङन्तद्वय घटितमिदं वाक्यम तथापि मुख्य विशेषतया एकस्मिन्नेव तिङन्त पदार्थे जानीहि पदोपस्थापिते पदार्थे मुख्य विशेषता तस्यामेव विशेषतायां विशेषभूते तस्मिन्नेव पदार्थे सर्वेपि पदार्थाः सर्वाणि पदानि तत्र अन्वितानि भवन्ति सर्वे पदार्थाः तत्र अन्वीयन्ते। अतः एक तिङ वाक्यम इत्याकारक वाक्यस्य इत्याकारकस्य वाक्यलक्षणस्य अहम व्रजानि हे देवदत्त त्वंजानीहि इत्यस्मिन् वाक्ये तिङन्तद्वये घटितेपि न विरोधः। नागेश भट्टः लिखति बहुव्रीहि समासस्य अत्र सत्वात्। अत्र एक तिंग वाक्यम इत्यस्य श्रूयमाण एक तिंग इत्यर्थः। श्रूयमाण उच्चार्यमाणं यदि एकं तिङं यद अत्र जानी इत्यस्य अध्याहारः क्रियते उच्चारितं नास्ति। अतः एतद् दिशा नागेशः इदं वार्तिकं योजयति। यद्यपि एक तिंग वाक्यम इत्यस्य अर्थः बहुव्रीहि समास द्वारा एकः तिङन्त पदोपस्थापिता पदार्था विशेष्या यस्मिन् तादृश पदार्थ बोधक पद घटितम जत समुदितम वाक्यम तद एक तिंग वाक्यम इति बहुव्रीहि समास द्वारा अत्र एतस्य लक्षणस्य तावत् समन्वयः नागेशेन क्रियते। अग्रे कथयति उद्देश्य विधेय भावः। उद्देश्य विधेय भावः वाक्यार्थः। हे देवदत्त अहम व्रजानि त्वंजानीहि हे राम मां पाहि इत्यत्र वाक्यार्थः कः उद्देश्य विधेय भावः। यतो हि संबोधन विभक्त्यन्त उपस्थापितस्य पदार्थस्य रक्षण क्रियायां जानै पदोपस्थापित ज्ञान क्रियायां उद्देश्य विधेय भावेन अन्वयः। उद्देश्य विधेय भावः आकांक्षया लभ्यते वाक्यशक्त्या वा लभ्यते। उद्देश्य विधेय भावः वाक्यार्थः। वैयाकरणानां मते संसर्गः वाक्यशक्त्या आगच्छति। नैयायिकानां मते उद्देश्य विधेय भाव संसर्गः आकांक्षया आगच्छति। आकांक्षा भाष्यत्वेन आगच्छति। पृथक पृथक दार्शनिकानां सिद्धान्तः किन्तु वाक्यार्थस्तु उद्देश्य विधेय भावः। तस्मात् अभिमुखी भवनानुकूल व्यापारः। अभिमुखी भवनं फलं वर्तते यच्च देवदत्ते तिष्ठति रामे तिष्ठति। अभिमुखी भवनं केन व्यापारेण उत्पद्यते तदा कथयति प्रयोक्ता यः प्रयोक्ता वर्तते यश्च हेराम इत्याकारक शब्द प्रयोगं करोति तर्हि हेराम इत्याकारक शब्द प्रयोग रूप व्यापारेण देवदत्तादौ राम पदार्थे च अभिमुखी भवनम आगच्छति। अतः सब हे देवदत्त हे राम इत्याकारक संबोधन विभक्त्यंत पद प्रयोग रूप व्यापारः अभिमुखी भवनानुकूल व्यापारः। अभिमुख सच व्यापारः हे राम हे देवदत्त इत्याकारक संबोधन प्रयोग रूपः यथा विक्लित्यनुकूल व्यापारः तथैव अत्रापि अभिमुखी भवनानुकूल व्यापारः सच व्यापारः कः शब्द प्रयोग रूपः हे राम हे देवदत्त इत्याकारक शब्द प्रयोग रूपः व्यापारः। एवंच शब्द प्रयोग अतएव लिखति अभिमुखी भवनानुकूल व्यापारश्च संबोधन विभक्त्यंत शब्द प्रयोग रूपः। अभिमुखी भवनोत्पादकः कश्चित् व्यापारः वर्तते। अभिमुखी भवनं क्रिया वर्तते या च क्रिया
देवदत्ते रामपदार्थे वर्तते सा च क्रिया फलात्मिका वर्तते तत्सा च फलात्मिका क्रिया कथम उत्पद्यते केन व्यापारेण उत्पद्यते तदा व्यापारस्य सत्वात् इदानीं व्यापारं वक्ति अत्र व्यापारः शब्द प्रयोग रूप व्यापारः यदा हे राम इत्याकारक शब्द प्रयोगः अस्माभिः क्रियते तदा अत्र राम पदार्थे देवदत्त पदार्थे अमुखी भवन रूपा क्रिया उत्पद्यते या सा च क्रिया संबोधन विभक्त्यंत पदार्थे तिष्ठति क्रिया क्रियावतो समवाय संबंधः अभिमुखी भवनम तावद प्रत्यार्थः सा च प्रत्यार्थः समवायेन देवदत्ते रामे च तिष्ठति अतः अभिमुखी भवत रामोद्देशकम मत्कर्मकम तत्कर्तृकम प्रेरणा विषयीभूतम रक्षणम ज्ञानम वा एतादृशं एतादृशः वाक्यार्थबोधः आगच्छति। अतएव अग्रे च लिखति देव नागेश भट्टः ब्रजान इत्यत्र प्राप्त काले लोट यदि प्रेरणायां लोट लकारः नास्ति भवद्भिदानीम् आशंकतां यत् प्राप्त काले लोट केन सूत्रेण तदा वक्तव्यं प्रैसाति सर्ग प्राप्त काले सुलोट इदं सूत्रं प्राप्त काले लोट विधायकं प्राप्त कालः यदा लोट लकारस्य अर्थात् विधि प्रेरणा नास्ति तदा प्रवृत्तिः निवृत्तिश्च फलं देवदत्ते नागमिष्यति कथं संबोधन विभक्त्यन्त प्रयोगः अतः जानीहि पदस्य अध्याहारः कर्तव्यः आगतम् एवञ्च निश्चितम जातम सिद्धांतभूतम इदम तत्वम जातम यत् संबोधन विभक्त्यंत पदोपस्थापितस्य अर्थस्य उद्देश्य विधेय भाव संबंधेन क्रियायाम अन्वयः अतएव नागेशकर अतएव धिंग अतएव गच्छ इत्याद्याहारे धिंग मूर्ख इत्यादौ प्रथमा यदि अस्माभिः प्रयोगः क्रियते धिंग मूर्ख यदि गच्छ क्रियाया अध्याहारः क्रियते धिंग मूर्ख त्वं गच्छ तो धिंग मूर्ख त्वं गच्छ इत्यत्र मूर्ख इत्यस्य अन्वयः गमन क्रियायां तदा प्रथमा विभक्ति क्यों संबोधने प्रथमा आगता यदि क्रियायाः अध्याहारः न क्रियते तदा संबोधन प्रथमा नैव भविष्यति यतो हि संबोधन विभक्त्यन्तस्य अन्वयः क्रियायां भवति धिंग मूर्ख इति वाक्ये गच्छ गमन गच्छ क्रिया नाध्याहार्यते तदा धिंग योगे द्वितीया कर्तव्या धिंग यदि गच्छ क्रिया अध्याहार्यते तदा संबोधनम् आगमिष्यति संबोधने प्रथमा वक्तव्या अतएव ग्रंथकारः लिखति अतएव संबोधन विभक्त्यन्तस्य क्रियायाम् अन्वयः इति अंगीकारादेव गच्छ इति अध्याहारे धिंग मूर्ख इत्यादौ संबोधन विभक्त्यन्ते प्रथमा अनध्याहारे यदि गच्छ इति अध्याहारः न क्रियते तदा धिक् योगे द्वितीया धिक् मूर्खम् इति द्वितीया आगमिष्यति अतः धिंग योगे द्वितीया यदि गच्छ अध्याहारः क्रियते तदा संबोधनत्वात् प्रथमा नाध्याहारः क्रियते तदा धिक् योगे द्वितीया इति बोध्यम एवं रीत्या संबोधने च सूत्रस्य समग्रं व्याख्यानं लघु शब्देन्दुशेखर दिशा यथा बुद्ध्या अस्माभिः भवतां तावत् पुरतः उपस्थापितम् एवं च अत्रैव अहं समापयामि सर्वेषां प्रति अस्माकं नमस्कारः अहं नमस्करोमि एवं धन्यवादं ज्ञापयामि अत्रैव समापयामि धन्यवादाः नमस्काराः।